श्री साईनाथाय नमः। श्री परमात्मने नमः। श्री राधा कृष्णाभ्याम नमः। श्रीमद् भागवत महापुराण प्रथम खंड। षष्ठ स्कंद अथ चतुर्दशोऽध्यायः। वृत्रासुर का पूर्व चरित्र। संस्कृत। परीक्षित उवाच। रजस्तमः स्वभावस्य ब्रह्मान् वृत्रस्य पाप्मनः नारायणे भगवती कथमासीत् दृढमते देवानां शुद्धसत्त्वानां ऋषीणां चामलात्मनां भक्तिर्मुकुन्दचरणे न प्रायेणोपजायते रजोभिः समसङ्ख्याता पार्थिवैरिह जन्तवः तेषां ये केचनेहन्ते श्रेयो वै मनुजादय प्रायो मुमुक्षवस्तेषां केचनैव द्विजोत्तम मुमुक्षूणां सहस्रेषु कश्चिन्मुच्येत सिद्ध्यति मुक्तानामपि सिद्धानां नारायण परायण सुदुर्लभ प्रशान्तात्मा कोटिष्वपि महामुने वृत्रस्तु स कथं पाप सर्वलोकोपतापन इत्थं दृढमतिः कृष्ण आसीत् संग्राम उल्बणे अत्र न संशयो भूयात् श्रोतुं कौतूहलं प्रभो यः पौरुषेण समरे सहस्राक्षमतोषयत्। सूत उवाच। परीक्षितोऽथ सम्प्रश्नं भगवान् बादरायणे निशम्य श्रद्धानस्य प्रतिनन्द्य वचो ब्रवीत्। श्रीशुक उवाच। ऋणुष्वावहितो राजन्नितिहासमिमं यथा श्रुतं द्वैपायनमुखान्नारदाद्येव लादपि आसीद् राजा सार्वभौमः शूरसेनेषु वै नृप चित्रकेतुरिति ख्यातो यस्यासीत् कामधुग्मही तस्य भार्या सहस्राणि दशाभवन् सान्तानि कश्चापि नृपो न लेभे तासु सन्तितम् रूपौदार्यवयो जन्म विद्यैश्वर्यश्रियादिभिः सम्पन्नस्य गुणैः सर्वैश्चिन्तावन्ध्यापतेरभूत् न तस्य सम्पदः सर्वा महिष्यो वामलोचनाः सार्वभौमस्य भूश्चेयं भवन् प्रीतिहेतवः तस्यैकदा तु भवन्मङ्गिरा भगवान् ऋषिः लोकाननुचरन्नेतान्नुपागच्छद्यदृच्छया तं पूजयित्वा विधिवत् प्रत्युत्थानार्हणादिभिः कृतातिथ्यमुपासीदत् सुखासीनं समाहित महर्षिस्तमुपासीनं प्रश्रयावनतं क्षितौ प्रतिपूज्य महाराज समाभाष्येदमब्रवीत्। अंगिरा उवाच। अपि तेनामयं स्वस्ति प्रकृतीनां तथात्मनः यथा प्रकृतिभिर्गुप्तः पुमान् राजापि सप्तभिः आत्मानं प्रकृतिश्वद्धा निधाय श्रेय आप्नुयात् राज्ञा तथा प्रकृतयो नरदेवाहितादयः। अपिदारा प्रजामात्या भृत्या श्रेण्योऽथ मन्त्रिणः पौराजानपदा भूपा आत्मजा वर्षवर्तिनः यस्यात्मानुवशश्चेत् तस्यात् सर्वे तद्वशगा इमे लोकासपाला यच्छन्ति सर्वे बलिमतन्द्रिता आत्मना प्रीयते नात्मा परतः स्वत एव वा लक्ष्ये लब्धकामं त्वां चिन्तया शबलं मुखम् एवं विकल्पितो राजन् विदुषा मुनिनापि सह प्रश्रयावनतोऽभ्याह प्रजाकामस्ततो मुनिम्। चित्रकेतुरुवाच। भगवन् किं न विदितं तपोज्ञानसमाधिभिः योगिनां ध्वस्तपानां
बहिरन्तःशरीरिषु तथापि पृच्छतो ब्रूयां ब्रह्मान्नात्मनि चिन्तितं भवतो विदुषश्चापि चोदितस्त्वदनुज्ञया लोकपालैरपि प्रार्थ्या साम्राज्यैश्वर्यसम्पदः न नन्दयन्त्यप्रजं मां क्षुत्रुर्काममिवापरे ततः पाहि महाभाग पूर्वैः सह गतं तमः यथा तरेम दुस्तारं प्रजया तद्विधेहिनः। श्रीशुकवाच इत्यर्थितः स भगवान् कृपालुर्ब्रह्मणः सुतः श्रपयित्वा चरुं त्वाष्ट्रं त्वष्टारमयजद्विभु ज्येष्ठा श्रेष्ठा च या राज्ञो महिषीणां च भारत नाम्ना कृतद्युतिस्तस्यै यज्ञोच्चिष्टमदाद्विज अथाह नृपतिं राजन् भवितैकस्त्वमात्मजः हर्षशोकप्रदस्तुभ्यामिति ब्रह्मसुतो ययौ सापि तत्प्राशनादेव चित्रकेतोरधारयत् गर्भं कृतद्युतिर्देवी कृत्तिकाग्नेरिवात्मजं तस्या अनुदिनं गर्भः शुक्लपक्ष इवोडुपः ववृधे शूरसेने शतेजसा शनकनृप अथ काल उपावृत्ते कुमारः समजायत जनयन् शूरसेनानां ऋण्वतां परमामुदं हृष्टो राजा कुमारस्य स्नातः शुचिललङ्कृतः वाचयित्वा शिशो विप्रैः कारयामास जातकं तेभ्यो हिरण्यं रजतं वासांस्याभरणानि च ग्रामान् हयान् गजान् प्रादाद् धेनूनामर्बुदानि षट् ववर्ष काममन्येषां पर्जन्य इव देहिनां धन्यं यशस्यमायुष्यं कुमारस्य महामना कृच्छ्रब्लब्धेऽथ राजर्षेस्तनयेऽनुनितं पितुः यथा नेह स्वस्य कृच्छ्राप्ते धने स्नेहोऽन्ववर्धत मातुस्त्वतितरां पुत्रे स्नेहो मोहसमुद्भव कृतद्युते सपत्नीनां प्रजाकामज्वरोऽभवत् चित्रकेतोरतिप्रीतिर्यथा दारे प्रजावती न तथान्येषु संज्ञे बालं लालयतोऽन्वहं तापर्यतप्यन्नात्मानं गर्हयन्त्योऽभ्यसूयया आनपत्येन दुःखेन राज्ञो नादरणेन च दिक्प्रजां स्त्रियं पापां प्रत्युश्चागृहसम्मतां सुप्रजाभिः सपत्नीभिर्दासीमिव तिरस्कृतां दासीनां को नु सन्तापः स्वामिनः परिचर्यया अभीक्ष्णं लब्धमानानां दास्या दासीव दुर्भगा एवं सन्दह्यमानानां सपत्न्या पुत्रसम्पदा राज्ञो सम्मतवृत्तीनां विद्वेषो बलवान् भूत् विद्वेषनष्टमतयः स्त्रियो दारुणचेतसः करं ददौ कुमाराय दुर्मर्षा नृपतिं प्रति कृतद्युतिर्जानन्ति सप्तनीनामघं महत् सुप्त एवैति सञ्चिन्त्य निरीक्ष्य व्यचरद्गृहे शयानं सुचिरं बालमुपधार्य मनीषिणी पुत्रमानय मे भद्रे इति धात्रीमचोदयत् सा शयानमुपव्रज्य दृष्ट्वा चोत्तारलोचनं प्राणेन्द्रियात्मभिस्त्यक्तं हतास्मीत्यपतद्भुवि तस्यास्तदा कर्ण्यभृशातुरं स्वरं घ्नत्या कराभ्यामुर उच्चकैरपि प्रविश्य राज्ञी त्वरयात्मजान्तिकं ददर्श बालं सहसामृतं सुतं पपात भूमौ परिवृद्धया शुचा मुमोह विभ्रष्टशिरोरुहाम्बरा
ततो नृपान्तः पुरवर्तिनो जना नराश्च नार्यश्च निशम्य रोदनम् आगत्य तुल्यव्यसनासु दुःखितास्ताश्च व्यलीकं रुरुद्धुः कृतागस श्रुत्वामृतं पुत्रमलक्षितान्तकं विनष्टदृष्टि प्रपतं स्खलन् पथि स्नेहानुबन्धैर्धितया शुचाभृशं विमूर्छितोऽनुप्रकृतिर्द्विजैर्वृतः पपात बालस्य स पादमूले मृतस्य विस्त्रस्तशिरोरुहाम्बरः दीर्घं श्वसन् बाष्पकलोपरोधतो निरुद्धकण्ठो न शशाक भाषितुं पतिं निरीक्ष्योरुषिचार्पितं तदा मृतं च बालं सुतमेकसन्तितं जनस्य राज्ञी प्रकृतेश्च हृद्रुजं सती दधाना विललापचित्रधा स्तनद्वयं कुङ्कुमगन्धमण्डितं निषिञ्चति साञ्जनबाष्पबिन्दुभिः विकीर्य केशान् विगल्स्त्रजसुतं शुशोच चित्रं कुरुरीव सुस्वरम् अहो विधातस्त्वमतीव बालिशो यस्त्वात्मसृष्ट्य प्रतिरूपमीहसि परेऽनुजीवत्य परस्य या मृतिर्विपर्यश्चेत्त्वमसि ध्रुवः पर न हि क्रमश्चेदिह मृत्युजन्मनो शरीरिणामस्तु तदात्मकर्मभिः यः स्नेहपाशो निजसर्गवृद्धये स्वयं कृतस्ते तमिमं विवृश्यसि त्वं तात नार्हसि च मां कृपणामनाथां यत्युं विचक्ष्व पितरं तव शोकतप्तम् अञ्जस्तरेम भवता प्रजदुस्तरं यत् ध्वान्तं न याह्य करुणेन यमेन दूरम् उत्तिष्ठता तत इमे शिशवो वयस्यास्त्वामावयन्ति नृपनन्दन संविहर्तुं सुप्तश्चिरं ह्याशनया च भवान् परीतो पुंक्ष्वस्तनं पिब शुचो हर न स्वकानाम् नाहं तनूज ददृशे हत्मङ्गलाते मुग्धस्मितं मुदितवीक्षणमाननाब्जं किं वा गतोऽस्य पुनरन्वयमन्यं लोकं नीतो घृणेन न शृणोमि कलागिरस्ते। श्रीशुकुवाच विलपन्त्यामृतं पुत्रमिति चित्रविलापने चित्रकेतुर्भृशं तप्तो मुक्तकण्ठोरुरोधः तयोर्विलपतः सर्वे दम्पत्योस्तदनुव्रता रुरुद स्म नरानार्यः सर्वमासीदचेतनम् एवं कश्मलमापन्नं नष्टसंख्यमनायकं यात्वाङ्गिरा नाम मुनिराजगाम स नारदः।